ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् ॐ महागणपतये नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवाणोचानमवशिष्यम् अवपुरस्तात् अवदक्षिणात्तात् अवपश्चात्तात् अवोत्तरात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुवरों गणादीं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुष्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः शैषा गणेश विद्या गणक ऋषिः ऋषद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्विभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय
एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ये तत सर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वत्र सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापादकोपपादकात् प्रमुच्यते सायमधीयानो दिवसकृतं पापन्नाशयति प्रातरधीयानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानः पापो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्ममर्थं कामं मोक्षं च विन्दति इदमसर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तं अनेनानुसाधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनस्रं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स मेधावान् भवति स यशोवान् भवति यो मोदकसहस्रेण यजति स वाञ्छितं फलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा दत्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत् भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो याति भुवनाभिपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्क्रीतो यै यज्ञयं भागमेतु राजस्पोषा यजमानस्य सन्तो अग्निर्मूर्धादिवः ककुत्पति पृथिव्या अयम् अपागुं रेतागुं सिजिन्वति स्योना पृथिवी भवानृक्षरा निवेशनी यच्चानः सर्म सप्रथाः क्षेत्रस्य पतिना भयगुं हितेनेव जयामसि घामस्वं घोषयित्ववासनो मृडादीदृशे प्रभः शुक्राय भानवे भरद्वगुं हव्यं मदिंसाग्नये सुपूतम् यो दैव्यानि मानुषा जनो गिष्यन्तर्विश्वाणि विद्मराजिगाति इन्द्राणि मासुरारिषु सुपत्नी महमश्रवम् न ह्यस्या अपरं जनजरसामरते पतिः इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गते अप्सु मे सोमो अब्रवीदन्तर्विश्वाणि भेषजा अग्निं च विश्वसम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमेभ्यो मन्ये उद्बुध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते सकुं सृजेतामयं च
पुनः गृह्णभग्यस्त्वा पितरय्यवानमन्वादागुंसि त्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधानि तदे पदम् समूढमस्य पागुंसुरे विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोऽस्म्यत्रे स्थो विष्णोऽस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा बृहस्पते अधियधर्यो अर्हाद्विमद्विपाधिक्रतुमज्जनेषु यद्धीत यच्चवसर्त प्रजात तस्मात् द्रविणन्देहि चित्रम् इन्द्रमरुत्व इह पाहि सोमय्यथा सार्याते अपि वस्सुतस्य तव प्रणीते तव सूरसर्वण्णाविवासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विषीमतः सुरुचो वेण आवः स बुद्ध्या उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवः सन्नो देवीरभिष्टया आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः प्रजापतेन त्वदेतान्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु भयज्ञस्यामपतयोरयीनाम् इमय्यमप्रस्तरमाहि सीताङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्राः कविसस्तावहन्ते नाराजन् हविषा मादयस्व कयानश्चित्रा भुवदूती सदा वृधः सखा कया सचिष्टया वृता आयङ्गौ प्रशिरक्रमीत सनन्मातरम् पुनः पितरम् च प्रयन्सुवः यत्ते देवी निर्हृतिरा भवन्तदामग्रीवा स्वविचर्त्यम् इदम् ते तद्विश्याम्यायुषो न मध्या तथा जीवः पितुमध्रि प्रमुक्तः केतुम् गृह्णन्न केतवेपेशो मर्या अपेशसे समुषद्भिरजायथा ब्रह्मा देवानाम् पदवीः कवीनाम् ऋषिर्विप्राणाम् महिषो मृगाणाम् श्येनो गृध्रा नागस्वधिधर्वणा नागुम् सोमः पवित्रमध्ये धिरे भन्ने सचित्र चित्रम् चितयन्तमस्मे चित्रक्षत्र चित्रतमम् वयोधाम् चन्द्रम् रयिम् पुरवीरम् बृहन्तम् चन्द्रचन्द्राभिर्गृणते युवस्व ॐ शान्तिः शान्तिः शान्तिः।